अथ श्री जगदम्बास्तोत्रम् वरदपुरनिवासिनीं निर्वधिसुखरूपिणीं निगमवनविहारिणीं मुनिजनजननीं भजे। विमलहृदयगाहिनीं विमलमतिसुवासिनीं सकलविभवधारिणीं मुनिजनजननीं भजे। विमलभजनसेविनीं त्वमिति तदसि बोधिनीं भजकसुजनतोषिणीं मुनिजनजननीं भजे। चिन्मलतनुशोभिनीं सुकृतिकुसुममालिनीं सकलसुगुणसुन्दरीं मुनिजनजननीं भजे। निजसुजनविभूषिणीं विमलविरतिदायिनीं निर्वधिसुखकारिणीं मुनिजनजननीं भजे। भजकभवविनाशिनीं विषयमसुखनिवारिणीं सकलभयविघातिनीं मुनिजनजननीं भजे। सुरनरपरिपालिनीं अमृतसुखसुवर्षिणीं कुजनकुमतिनाशिनीं मुनिजनजननीं भजे। अशुभपदनिवारिणीं अशुभगतिनिरोधिनीं सकलशुभविवर्धनीं मुनिजनजननीं भजे। निगमसुगमधर्मिणीं श्रुतिकृतिजनतारिणीं निगममतिवितारिणीं मुनिजनजननीं भजे। अचलपदविधायिनीं विचलसुखदर्शिनीं सकलजनहितैषिणीं मुनिजनजननीं भजे। श्रीधरेण कृतं स्तोत्रं विजयादशमीदिने ये पठन्ति मुदा भक्त्या ते नरा मोक्षभागिनः। इति श्रीमत्परमहंसपरिव्राजकाचार्य सद्गुरु भगवान् श्रीधर स्वामी महाराज विरचितं श्रीजगदम्बास्तोत्रं सम्पूर्णम्। अथ श्रीजगदम्बास्तोत्रं वरदपुरनिवासिनीं निर्वधिसुखरूपिणीं निगमवनविहारिणीं मुनिजनजननीं भजे। विमलहृदयगाहिनीं विमलमतिसुवासिनीं सकलविभवधारिणीं मुनिजनजननीं भजे। विमलभजनसेविनीं त्वमिति तदसि बोधिनीं भजकसुजनतोषिणीं मुनिजनजननीं भजे। चिन्मलतनुशोभिनीं सुकृतिकुसुममालिनीं सकलसुगुणसुन्दरीं मुनिजनजननीं भजे। निजसुजनविभूषिणीं विमलविरतिदायिनीं निर्वधिसुखकारिणीं मुनिजनजननीं भजे। भजकभवविनाशिनीं विषयमसुखनिवारिणीं सकलभयविघातिनीं मुनिजनजननीं भजे। सुरनरपरिपालिनीं अमृतसुखसुवर्षिणीं कुजनकुमतिनाशिनीं मुनिजनजननीं भजे। अशुभपदनिवारिणीं अशुभगतिनिरोधिनीं सकलशुभविवर्धनीं मुनिजनजननीं भजे। निगमसुगमधर्मिणीं श्रुतिकृतिजनतारिणीं निगममतिवितारिणीं मुनिजनजननीं भजे। अचलपदविधायिनीं विचलसुखदर्शिनीं सकलजनहितैषिणीं मुनिजनजननीं भजे। श्रीधरेण कृतं स्तोत्रं विजयादशमीदिने ये पठन्ति मुदा भक्त्या ते नरा मोक्षभागिनः। इति श्रीमत्परमहंसपरिव्राजकाचार्य सद्गुरु भगवान् श्रीधर स्वामी महाराज विरचितं श्रीजगदम्बास्तोत्रं सम्पूर्णम्। अथ श्रीजगदम्बास्तोत्रं वरदपुरनिवासिनीं निर्वधिसुखरूपिणीं
निगमवनविहारिणीं मुनिजनजननीं भजे। विमलहृदयगाहिनीं विमलमतिसुवासिनीं सकलविभवधारिणीं मुनिजनजननीं भजे। विमलभजनसेविनीं त्वमिति तदसि बोधिनीं भजकसुजनतोषिणीं मुनिजनजननीं भजे। चिन्मलतनुशोभिनीं सुकृतिकुसुममालिनीं सकलसुगुणसुन्दरीं मुनिजनजननीं भजे। निजसुजनविभूषिणीं विमलविरतिदायिनीं निरवधिसुखकारिणीं मुनिजनजननीं भजे। भजकभवविनाशिनीं विषयमसुखनिवारिणीं सकलभयविघातिनीं मुनिजनजननीं भजे। सुरनरपरिपालिनीं अमृतसुखसुवर्षिणीं कुजनकुमतिनाशिनीं मुनिजनजननीं भजे। अशुभपदनिवारिणीं अशुभगतिनिरोधिनीं सकलशुभविवर्धनीं मुनिजनजननीं भजे। निगमसुगमधर्मिणीं श्रुतिकृतिजनतारिणीं निगममतिवितारिणीं मुनिजनजननीं भजे। अचलपदविधायिनीं विचलसुखदर्शिनीं सकलजनहितैषिणीं मुनिजनजननीं भजे। श्रीधरेण कृतं स्तोत्रं विजयादशमीदिने ये पठन्ति मुदा भक्त्या ते नरा मोक्षभागिनः। इति श्रीमत्परमहंसपरिव्राजकाचार्य सद्गुरु भगवान् श्रीधर स्वामी महाराज विरचितं श्रीजगदम्बास्तोत्रं सम्पूर्णम्। अथ श्रीजगदम्बास्तोत्रम्। वरदपुरनिवासिनीं निरवधिसुखरूपिणीं निगमवनविहारिणीं मुनिजनजननीं भजे। विमलहृदयगाहिनीं विमलमतिसुवासिनीं सकलविभवधारिणीं मुनिजनजननीं भजे। विमलभजनसेविनीं त्वमिति तदसि बोधिनीं भजकसुजनतोषिणीं मुनिजनजननीं भजे। चिन्मलतनुशोभिनीं सुकृतिकुसुममालिनीं सकलसुगुणसुन्दरीं मुनिजनजननीं भजे। निजसुजनविभूषिणीं विमलविरतिदायिनीं निरवधिसुखकारिणीं मुनिजनजननीं भजे। भजकभवविनाशिनीं विषयमसुखनिवारिणीं सकलभयविघातिनीं मुनिजनजननीं भजे। सुरनरपरिपालिनीं अमृतसुखसुवर्षिणीं कुजनकुमतिनाशिनीं मुनिजनजननीं भजे। अशुभपदनिवारिणीं अशुभगतिनिरोधिनीं सकलशुभविवर्धनीं मुनिजनजननीं भजे। निगमसुगमधर्मिणीं श्रुतिकृतिजनतारिणीं निगममतिवितारिणीं मुनिजनजननीं भजे। अचलपदविधायिनीं विचलसुखदर्शिनीं सकलजनहितैषिणीं मुनिजनजननीं भजे। श्रीधरेण कृतं स्तोत्रं विजयादशमीदिने ये पठन्ति मुदा भक्त्या ते नरा मोक्षभागिनः। इति श्रीमत्परमहंसपरिव्राजकाचार्य सद्गुरु भगवान् श्रीधर स्वामी महाराज विरचितं श्रीजगदम्बास्तोत्रं सम्पूर्णम्। अथ श्रीजगदम्बास्तोत्रम्। वरदपुरनिवासिनीं निरवधिसुखरूपिणीं निगमवनविहारिणीं मुनिजनजननीं भजे। विमलहृदयगाहिनीं विमलमतिसुवासिनीं
सकलविभवधारिणीं मुनिजनजननीं भजे। विमलभजनसेविनीं त्वमिति तदसि बोधिनीं भजकसुजनतोषिणीं मुनिजनजननीं भजे। चिन्मलतनुशोभिनीं सुकृतिकुसुममालिनीं सकलसुगुणसुन्दरीं मुनिजनजननीं भजे। निजसुजनविभूषिणीं विमलविरतिदायिनीं निरवधिसुखकारिणीं मुनिजनजननीं भजे। भजकभवविनाशिनीं विषयमसुखनिवारिणीं सकलभयविघातिनीं मुनिजनजननीं भजे। सुरनरपरिपालिनीं अमृतसुखसुवर्षिणीं कुजनकुमतिनाशिनीं मुनिजनजननीं भजे। अशुभपदनिवारिणीं अशुभगतिनिरोधिनीं सकलशुभविवर्धनीं मुनिजनजननीं भजे। निगमसुगमधर्मिणीं श्रुतिकृतिजनतारिणीं निगममतिवितारिणीं मुनिजनजननीं भजे। अचलपदविधायिनीं विचलसुखदर्शिनीं सकलजनहितैषिणीं मुनिजनजननीं भजे। श्रीधरेण कृतं स्तोत्रं विजयादशमीदिने ये पठन्ति मुदा भक्त्या ते नरा मोक्षभागिनः। इति श्रीमत्परमहंसपरिव्राजकाचार्य सद्गुरु भगवान् श्रीधर स्वामी महाराज विरचितं श्रीजगदम्बास्तोत्रं सम्पूर्णम्। अथ श्रीजगदम्बास्तोत्रम्। वरदपुरनिवासिनीं निरवधिसुखरूपिणीं निगमवनविहारिणीं मुनिजनजननीं भजे। विमलहृदयगाहिनीं विमलमतिसुवासिनीं सकलविभवधारिणीं मुनिजनजननीं भजे। विमलभजनसेविनीं त्वमिति तदसि बोधिनीं भजकसुजनतोषिणीं मुनिजनजननीं भजे। चिन्मलतनुशोभिनीं सुकृतिकुसुममालिनीं सकलसुगुणसुन्दरीं मुनिजनजननीं भजे। निजसुजनविभूषिणीं विमलविरतिदायिनीं निरवधिसुखकारिणीं मुनिजनजननीं भजे। भजकभवविनाशिनीं विषयमसुखनिवारिणीं सकलभयविघातिनीं मुनिजनजननीं भजे। सुरनरपरिपालिनीं अमृतसुखसुवर्षिणीं कुजनकुमतिनाशिनीं मुनिजनजननीं भजे। अशुभपदनिवारिणीं अशुभगतिनिरोधिनीं सकलशुभविवर्धनीं मुनिजनजननीं भजे। निगमसुगमधर्मिणीं श्रुतिकृतिजनतारिणीं निगममतिवितारिणीं मुनिजनजननीं भजे। अचलपदविधायिनीं विचलसुखदर्शिनीं सकलजनहितैषिणीं मुनिजनजननीं भजे। श्रीधरेण कृतं स्तोत्रं विजयादशमीदिने ये पठन्ति मुदा भक्त्या ते नरा मोक्षभागिनः। इति श्रीमत्परमहंसपरिव्राजकाचार्य सद्गुरु भगवान् श्रीधर स्वामी महाराज विरचितं श्रीजगदम्बास्तोत्रं सम्पूर्णम्। अथ श्रीजगदम्बास्तोत्रम्। वरदपुरनिवासिनीं निरवधिसुखरूपिणीं निगमवनविहारिणीं मुनिजनजननीं भजे। विमलहृदयगाहिनीं विमलमतिसुवासिनीं सकलविभवधारिणीं मुनिजनजननीं भजे। विमलभजनसेविनीं त्वमिति तदसि बोधिनीं
भजकसुजनतोषिणीं मुनिजनजननीं भजे। चिन्मलतनुशोभिनीं सुकृतिकुसुममालिनीं सकलसुगुणसुन्दरीं मुनिजनजननीं भजे। निजसुजनविभूषिणीं विमलविरतिदायिनीं निरवधिसुखकारिणीं मुनिजनजननीं भजे। भजकभवविनाशिनीं विषयमसुखनिवारिणीं सकलभयविघातिनीं मुनिजनजननीं भजे। सुरनरपरिपालिनीं अमृतसुखसुवर्षिणीं कुजनकुमतिनाशिनीं मुनिजनजननीं भजे। अशुभपदनिवारिणीं अशुभगतिनिरोधिनीं सकलशुभविवर्धनीं मुनिजनजननीं भजे। निगमसुगमधर्मिणीं श्रुतिकृतिजनतारिणीं निगममतिवितारिणीं मुनिजनजननीं भजे। अचलपदविधायिनीं विचलसुखदर्शिनीं सकलजनहितैषिणीं मुनिजनजननीं भजे। श्रीधरेण कृतं स्तोत्रं विजयादशमीदिने ये पठन्ति मुदा भक्त्या ते नरा मोक्षभागिनः। इति श्रीमत्परमहंसपरिव्राजकाचार्य सद्गुरु भगवान् श्रीधर स्वामी महाराज विरचितं श्रीजगदम्बास्तोत्रं सम्पूर्णम्। अथ श्रीजगदम्बास्तोत्रं। वरदपुरनिवासिनीं निरवधिसुखरूपिणीं निगमवनविहारिणीं मुनिजनजननीं भजे। विमलहृदयगाहिनीं विमलमतिसुवासिनीं सकलविभवधारिणीं मुनिजनजननीं भजे। विमलभजनसेविनीं त्वमिति तदसि बोधिनीं भजकसुजनतोषिणीं मुनिजनजननीं भजे। चिन्मलतनुशोभिनीं सुकृतिकुसुममालिनीं सकलसुगुणसुन्दरीं मुनिजनजननीं भजे। निजसुजनविभूषिणीं विमलविरतिदायिनीं निरवधिसुखकारिणीं मुनिजनजननीं भजे। भजकभवविनाशिनीं विषयमसुखनिवारिणीं सकलभयविघातिनीं मुनिजनजननीं भजे। सुरनरपरिपालिनीं अमृतसुखसुवर्षिणीं कुजनकुमतिनाशिनीं मुनिजनजननीं भजे। अशुभपदनिवारिणीं अशुभगतिनिरोधिनीं सकलशुभविवर्धनीं मुनिजनजननीं भजे। निगमसुगमधर्मिणीं श्रुतिकृतिजनतारिणीं निगममतिवितारिणीं मुनिजनजननीं भजे। अचलपदविधायिनीं विचलसुखदर्शिनीं सकलजनहितैषिणीं मुनिजनजननीं भजे। श्रीधरेण कृतं स्तोत्रं विजयादशमीदिने ये पठन्ति मुदा भक्त्या ते नरा मोक्षभागिनः। इति श्रीमत्परमहंसपरिव्राजकाचार्य सद्गुरु भगवान् श्रीधर स्वामी महाराज विरचितं श्रीजगदम्बास्तोत्रं सम्पूर्णम्। अथ श्रीजगदम्बास्तोत्रं। वरदपुरनिवासिनीं निरवधिसुखरूपिणीं निगमवनविहारिणीं मुनिजनजननीं भजे। विमलहृदयगाहिनीं विमलमतिसुवासिनीं सकलविभवधारिणीं मुनिजनजननीं भजे। विमलभजनसेविनीं त्वमिति तदसि बोधिनीं भजकसुजनतोषिणीं मुनिजनजननीं भजे। चिन्मलतनुशोभिनीं सुकृतिकुसुममालिनीं
सकलसुगुणसुन्दरीं मुनिजनजननीं भजे। निजसुजनविभूषिणीं विमलविरतिदायिनीं निरवधिसुखकारिणीं मुनिजनजननीं भजे। भजकभवविनाशिनीं विषयमसुखनिवारिणीं सकलभयविघातिनीं मुनिजनजननीं भजे। सुरनरपरिपालिनीं अमृतसुखसुवर्षिणीं कुजनकुमतिनाशिनीं मुनिजनजननीं भजे। अशुभपदनिवारिणीं अशुभगतिनिरोधिनीं सकलशुभविवर्धनीं मुनिजनजननीं भजे। निगमसुगमधर्मिणीं श्रुतिकृतिजनतारिणीं निगममतिवितारिणीं मुनिजनजननीं भजे। अचलपदविधायिनीं विचलसुखदर्शिनीं सकलजनहितैषिणीं मुनिजनजननीं भजे। श्रीधरेण कृतं स्तोत्रं विजयादशमीदिने ये पठन्ति मुदा भक्त्या ते नरा मोक्षभागिनः। इति श्रीमत्परमहंसपरिव्राजकाचार्य सद्गुरु भगवान् श्रीधर स्वामी महाराज विरचितं श्रीजगदम्बास्तोत्रं सम्पूर्णम्। अथ श्रीजगदम्बास्तोत्रं। वरदपुरनिवासिनीं निरवधिसुखरूपिणीं निगमवनविहारिणीं मुनिजनजननीं भजे। विमलहृदयगाहिनीं विमलमतिसुवासिनीं सकलविभवधारिणीं मुनिजनजननीं भजे। विमलभजनसेविनीं त्वमिति तदसि बोधिनीं भजकसुजनतोषिणीं मुनिजनजननीं भजे। चिन्मलतनुशोभिनीं सुकृतिकुसुममालिनीं सकलसुगुणसुन्दरीं मुनिजनजननीं भजे। निजसुजनविभूषिणीं विमलविरतिदायिनीं निरवधिसुखकारिणीं मुनिजनजननीं भजे। भजकभवविनाशिनीं विषयमसुखनिवारिणीं सकलभयविघातिनीं मुनिजनजननीं भजे। सुरनरपरिपालिनीं अमृतसुखसुवर्षिणीं कुजनकुमतिनाशिनीं मुनिजनजननीं भजे। अशुभपदनिवारिणीं अशुभगतिनिरोधिनीं सकलशुभविवर्धनीं मुनिजनजननीं भजे। निगमसुगमधर्मिणीं श्रुतिकृतिजनतारिणीं निगममतिवितारिणीं मुनिजनजननीं भजे। अचलपदविधायिनीं विचलसुखदर्शिनीं सकलजनहितैषिणीं मुनिजनजननीं भजे। श्रीधरेण कृतं स्तोत्रं विजयादशमीदिने ये पठन्ति मुदा भक्त्या ते नरा मोक्षभागिनः। इति श्रीमत्परमहंसपरिव्राजकाचार्य सद्गुरु भगवान् श्रीधर स्वामी महाराज विरचितं श्रीजगदम्बास्तोत्रं सम्पूर्णम्। अथ श्रीजगदम्बास्तोत्रं। वरदपुरनिवासिनीं निरवधिसुखरूपिणीं निगमवनविहारिणीं मुनिजनजननीं भजे। विमलहृदयगाहिनीं विमलमतिसुवासिनीं सकलविभवधारिणीं मुनिजनजननीं भजे। विमलभजनसेविनीं त्वमिति तदसि बोधिनीं भजकसुजनतोषिणीं मुनिजनजननीं भजे। चिन्मलतनुशोभिनीं सुकृतिकुसुममालिनीं सकलसुगुणसुन्दरीं मुनिजनजननीं भजे। निजसुजनविभूषिणीं विमलविरतिदायिनीं
निरवधिसुखकारिणीं मुनिजनजननीं भजे। भजक भवविनाशिनीं विषयं सुखनिवारिणीं सकलभयविघातिनीं मुनिजनजननीं भजे। सुरनरपरिपालिनीम् अमृतसुखसुवर्षिणीं कुजनकुमतिनाशिनीं मुनिजनजननीं भजे। अशुभपदनिवारिणीम् अशुभगतिनिरोधिनीं सकलशुभविवर्धनीं मुनिजनजननीं भजे। निगमसुगमधर्मिणीं श्रुतिकृतिजनतारिणीं निगममतिवितारिणीं मुनिजनजननीं भजे। अचलपदविधायिनीं विचलसुखदर्शिनीं सकलजनहितैषिणीं मुनिजनजननीं भजे। श्रीधरेण कृतं स्तोत्रं विजयादशमीदिने ये पठन्ति मुदा भक्त्या ते नरा मोक्षभागिनः। इति श्रीमत्परमहंसपरिव्राजकाचार्य सद्गुरु भगवान् श्रीधर स्वामी महाराज विरचितं श्रीजगदम्बा स्तोत्रं सम्पूर्णम्।